अनाथवत्सलामाद्याम् अत्रिकुमारवल्लभा वन्देऽहं मनघादेवीम् अभीष्टसिद्धिदायिनी। अतुल्यगुणसम्पन्ना अणिमादिसुताम्बिकां वन्देऽहं मनघादेवीम् अष्टपुत्रकुटुम्बिनी। अनन्तयोगचैतन्याम् आज्ञाबलप्रदायिनीं वन्देऽहं मनघादेवीम् आत्रेयगृहदीपिका। अनर्घ्यरत्नसङ्काशाम्।